ॐ श्रीगणेशाय नमः। आदित्यहृदयस्तोत्रम्। ॐ अस्य श्रीमदादित्यकवचस्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतिश्छन्दसि गृणीरिति बीजम् सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्ट्वा परया भक्त्या वालखिल्यादिभिर्भृताम् देवासुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टिताम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृणे पातो शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातो श्रुतिः पातो प्रभाकरः घ्राणं पातो सदा भानुः अर्कं पातो मुखं तथा जिह्वां पातो जगन्नाथः कंठं पातो विभावसुः स्कन्धौ ग्रहपतिः पातो भुजौ पातो प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्व नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शृङ्खिणी उरु पातु सुरश्रेष्ठो जानूनि पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्रिसम्पतिः पादौ बृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कश्चित् वेद